मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथघटस्थली पुस्तकं च मालां च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितम्। ॐ। रक्तवसनं पिण्यनाथ घटस्थली पुस्तकं चक्षमालं च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितं। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथ घटस्थली पुस्तकं चक्षमालं च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितं। ॐ बन्धुककुसुमाभासं पञ्चमुण्डाधिवासिनीं स्फुरचन्द्रकलारत्न मुकुटं मुण्डमालिनीं त्रिनेत्रं रक्तवसनं पिण्यनाथ घटस्थली पुस्तकं चक्षमालं च वरदं च भयङ्क्रमात् विधतिं संस्मरे नित्यं मुतराम्यमानितं।